सप्तषष्टितमः सर्गः। गृध्रराजदर्शनम्। पूर्वजोऽप्युक्तमात्रस्तु लक्ष्मणेन सुभाषितं सारग्राही महासारं प्रतिजग्राह राघवः सन्निगृह्य महाबाहुः प्रवृद्धं रोषमात्मनः अवष्टभ्य धनुश्चित्रं रामो लक्ष्मणमब्रवीत् किं करिष्यावहे वत्स क्व वा गच्छाव लक्ष्मण केनोपायेन पश्यावा सीतामिति विचिन्तया तन्तथा परितापार्तं लक्ष्मणो राममब्रवीत् इदमेव जनस्थानं त्वमन्वेषितुमर्हसि राक्षसैर्बहुभिः कीर्णं नानाद्रुमलतायुतं सन्तीह गिरिदुर्गाणि निर्दराः कन्दराणि च गुहाश्च विविधाघोरा नानामृगगणाकुलाः आवासाः किन्नराणां च गन्धर्वभवनानि च तानि युक्तो मया सार्धं समन्वेषितुमर्हसि त्वद्विधा बुद्धिसम्पन्ना महात्मानो नरषभाः आपत्सु न प्रकम्पन्ते वायुवेगैरिवाचलाः इत्युक्तस्तद्वनं सर्वं विचचार स लक्ष्मणः क्रुद्धो रामः शरं घोरं सन्धाय धनुषिक्षुरं ततः पर्वतकूटाभं महाभागं द्विजोत्तमं ददर्श पतितं भूमौ क्षतजार्द्रं जटायुषं तन्दृष्ट्वा गिरिशृङ्गाभं रामो लक्ष्मणमब्रवीत् अनेन सीता वैदेही भक्षिता नात्र संशयः गृध्ररूपमिदं व्यक्तं रक्षो भ्रमति काननं भक्षयित्वा विशालाक्षीमास्ते सीतामिथा सुखं येनं मथिष्ये दीप्तास्यैर्घोरैर्बाणैरजिह्मगैः इत्युक्त्वाभ्यपतद्गृध्रं सन्धाय धनुषिक्षुरं क्रुद्धो रामः समुद्रान्तां चालयन्निव मेदिनीं तन्दीनं दीनया वाचा सफेनं रुधिरं वमन् अभ्यभाषितपक्षीं तु रामं दशरथात्मजं यामोषधिमिवायुष्मन् वेशासि महावने सा देवी मम च प्राणा रावणो भयं हृतं त्वया विरहिता देवी लक्ष्मणेन च राघव ह्रियमाणा मया दृष्टा रावणेन बलीयसा सीतामभ्यवपन्नेऽहं रावणश्चरणो मया विध्वस्त सीतरतश्चत्रः पतितो धरणीतले एतदस्य धनुर्भग्नमेते चास्य शरास्तथा अयमस्य रणे रामः भग्नः साङ्ग्रामिको रथः अयन्तो सारथिस्थस्य मत्पक्षनिहतो भुवि परिश्रान्तस्य मे पक्षौ चित्वा खड्गेन रावणः सीतामादाय वैदेहीमुत्पपात विहायसं रक्षसा निहतं पूर्वं न मां हन्तुं त्वमर्हसि रामस्तस्य तु विज्ञाय बाष्पपूर्णमुखस्तदा द्विगुणीकृततापार्तः सीतासक्तां प्रियां कथां श्रुत्वा जटायुषो वाक्यं रामः सौमित्रिणा सह गृध्रराजं परिष्वज्य परित्यज्य महद्धनुः नीपपातावशो भूमौ रुरोध सह लक्ष्मणः एकमेकायने दुर्गे निःश्वसन्तं कथञ्चन समीक्ष्य दुःखिततरो रामः सौमित्रिमब्रवीत् राज्याद्भ्रंशो वने वासः सीता नष्टा द्विजोहतः ईदृशीयं मम लक्ष्मीर्निर्दहेदपि पावकं सम्पूर्णमपि चेदद्य प्रतरेयं महोदधिं सोऽपि नूनं मम लक्ष्म्या विशुत्येत्सरितां पतिः नास्त्या भाग्यतरो लोके मत्तेऽस्मिन् सचराचरे येनेयं महती प्राप्ता मया व्यसनमागुरा अयं पितृवरस्यो मे गृध्रराजो जरान्वितः शेते विनहितो भूमौ मम भाग्यविपर्ययात् इत्येवमुक्त्वा बहुशो राघवः सह लक्ष्मणः जटायुषं च पस्पर्शं पितृस्नेहं विदर्शयन् निकृत्तपक्षं रुधिरावसिक्तं सगृध्रराजं परिरभ्य रामः क्व मैथिली प्राणसमाममेति विमुच्य वाचन्निपपातभूमौ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अरण्यकाण्डे गृध्रराजदर्शनं नाम सप्तषष्टितमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।